सर्वेभ्यः अष्टाध्यायीकक्षार्थं स्वागतम्। मङ्गलश्लोककथनेन कक्षायाः प्रारम्भं कुर्मः। येनाक्षरसमां नाजमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। अज्ञानान्धस्य लोकस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ सप्तमोऽध्यायः द्वितीयः पादः। विहान् सिचिवृद्धिः परस्मैपदेषु सिचिवृद्धिः परस्मैपदेषु सिचिवृद्धिः परस्मैपदेषु अतोऽल्रान्तस्य अतोऽल्रान्तस्य वदप्रजहलन्तस्याचः वदव्रजहलन्तस्याचः नेटि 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 ह्यन्तक्षणश्वसजागृणिष्येदिताम् ह्यन्तक्षणश्वसजागृणिष्वेदिताम् ह्यन्तक्षणश्वसजागृणिष्वेदिताम् पूर्णोतेर्विभाषा ऊर्णोतेर्विभाषा अतो हलादेर्लघोः अतो हलादेर्लघोः नेड्वशीकृति नेड्वशीकृति तितुत्र तथसि सुसरकसेषु च तितुत्र तथसि सुसरकसेषु च तितुत्र तथसि सुसरकसेषु च एका च उपदेशेऽनुदात्तात् एका च उपदेशेऽनुदात्तात् श्रुकः इति श्रियुकः किति सनिग्रहगुहोश्च सनिग्रहगुहोश्च कृसृभृवृस्तुद्रुस्रुश्रुवो लिटि कृस्रभृवृस्तुद्रुसृष्रुवो लिटि श्वीदितो निष्ठायाम् श्वीदितो निष्ठायाम् यस्य विभाषा यस्य विभाषा आदितश्च आदितश्च विभाषा भावादिकर्मणोः विभाषाभावादिकर्मणोः युद्धस्वान्तध्वान्तलग्नं लिष्टविरिभ्रभाण्डबाढानि मन्थमनस्तमःसक्ता विस्पष्टस्वरानायासभृशेषु क्षुब्धस्वान्तध्वान्तलग्नं लिष्टविरिब्धफाण्डबाढानि मन्थमनस्तमःसक्ता विस्पष्टस्वरानायासभृशेषु क्षुब्धस्वान्तध्वान्तलग्नं लिष्टविरिब्धफाण्डबाढानि मन्थमनस्तमःसक्ता विस्पष्टस्वरानायासभृशेषु धृशिषसि वैयात्ये धृषिषसि वैयात्ये दृढस्थूलबलयोः दृढस्थूलबलयोः
दृढस्थूलबलयोः प्रभौ परिवृढः प्रभौ परिवृढः प्रभौ परिवृढः कृच्छ्रगहनयोः कषः कृच्छ्रगहनयोः कषः कृच्छ्रगहनयोः कषः घुषिरविशब्दने घुषिरविशब्दने खुशिरविशब्दने अर्धे सन्निविभ्यः अर्धे सन्निविभ्यः अर्धे सन्निविभ्यः अभेष्टाविदूर्ये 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 नेरध्ययने वृत्तम् नेरध्ययने वृत्तम् नेरध्ययने वृत्तम् वादान्तशान्तपूर्णदत्तस्पष्टच्छन्नज्ञप्ताः वादान्तशान्तपूर्णदस्तस्पष्टच्छन्न वादान्तशान्तपूर्णदस्तस्पष्टच्छन्न ऋष्यमत्सरसङ्घुषा स्वानाम् ऋष्यमत्वरसङ्घुषास्वनाम् ऋष्यमत्वरसङ्घुषास्वनाम् ऋष्यमत्सरसङ्घुषा स्वनाम् ऋष्यमत्वरसङ्घुषास्वनाम् ऋष्यमत्वरसङ्घुषास्वनाम् हृषेर्लोमसु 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 अपचितश्च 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 हृह्वरेच्छन्दसि हृह्वरेश्छन्दसि हृह्वरेश्छन्दसि अपरिहृताश्च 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 सोमेह्वरितः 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 ग्रसितस्कभितस्तभित ग्रसितस्कभितस्तभितचत्तविकस्ताविषत्रिशंस्पृशास्त्रुतरुतृवरुतृवरुत्रीरुज्ज्वलिति क्षरिति क्षमिति वमित्यमितीति च ग्रसितस्कभितस्तभितोत्तभितचत्तविकस्ता विषस्त्रिशंस्त्रिशास्त्रितरुतृतरुतृवरुतृवरुत्री रुज्ज्वलिति क्षरिति क्षमिति वमित्यमितीति च ग्रसितस्कभितस्तभितोत्तभितचत्तविकस्ता विषस्त्रिशंस्त्रिशास्त्रितरुतृतरुतृवरुतृवरुत्री रुज्ज्वलिति क्षरिति क्षमिति वमित्यमितीति च आर्धधातुकस्येड्वलादेः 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 स्नुक्रमोरनात्मनेपदनिमित्ते स्नुक्रमोरनात्मने पदनिमित्ते स्नुक्रमोरनात्मने पदनिमित्ते ग्रहोलिटि दीर्घः ग्रहोलिटि दीर्घः ग्रहोलिटि दीर्घः वृतो वा वृतो वा वृतो वा न लिङि नलिनि नलिनि सिचि च परस्मैपदेषु सिचि च परस्मैपदेषु सिचि च परस्मैपदेषु इत्सनि वा इत्सनि वा इत्सनि वा लिङ्सिचोरात्मनेपदेषु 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 ऋतश्च संयोगादेः ऋतश्च संयोगादेः ऋतश्च संयोगादेः स्वरति सूति सूयति धूयोदितो वा स्वरति सूति सूयति धूम्योदितो वा स्वरति सूति सूयति धूम्योदितो वा रथादिभ्यश्च रथादिभ्यश्च रथादिभ्यश्च
निरः कुशः निरः कुशः निरः कुशः इण्निष्ठायाम् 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 तीषसः लुभरुषरिषः तीषसः लुभरुषरिषः तीषसः लुभरुषरिषः तनीवन्तद्भ्रश्जदम्भुश्रिस्मृयून्नुभरत्न्यपि सनाम् सनीवन्तर्धभ्रश्चदम्भुश्रिस्मृयूर्णुभरत्यपि सनाम् सनीवन्तर्धभ्रश्चदम्भुश्रिस्मृयूर्णुभरत्यपि सनाम् क्लिशक्त्वा निष्ठयोः क्लिशः त्वानिष्ठयोः क्लिशः त्वानिष्ठयोः पूङश्च ऊङश्च ऊङश्च वसति क्षुधोरिट् वसति क्षुधोरिट् वसति क्षुधोरिट् अञ्चेः पूजायाम् अञ्चेः पूजायाम् अञ्चेः पूजायाम् लुभो विमोहने लुभो विमोहने लुभो विमोहने दृव्रत्योः त्वि दृव्रष्ट्योः त्वि दृव्रष्ट्योः त्वि उदितो वा उदितो वा उदितो वा तेऽसिचिकृतधृतधृतधृतनृतः शेषिचिकृतचृतच्छ्रितत्रिदनृतः शेषिचिकृतचृतच्छ्रितनृतनृतः धृतनृतः शेषिचिकृतचृतच्छ्रितत्रिदनृतः शेषिचिकृतचृतच्छ्रितत्रिदनृतः गमेरिट्परस्मैपदेषु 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 न वृद्भ्यश्चतुर्भ्यः न वृद्भ्यश्चतुर्भ्यः न वृद्भ्यश्चतुर्भ्यः तासि च क्लृपः तासि च क्लृपः तासि च क्लृपः अचस्तात्त्वत्थल्यनिटो नित्यम् अचस्तास्वत्थल्यनिटो नित्यम् अचस्तास्वत्थल्यनिटो नित्यम् उपदेशे त्वतः उपदेशे त्वतः उपदेशे त्वतः ऋतो भारद्वाजस्य ऋतो भारद्वाजस्य ऋतो भारद्वाजस्य बभूथा ततन्थजगृम्भववत्थेति निगमे बभूथा ततन्थजगृम्भ ववर्थेति निगमे बभूथा ततन्थजगृम्भ ववर्थेति निगमे विभाषा सृजिदृशोः विभाषा सृजिदृशोः विभाषा सृजिदृशोः इडत्यर्तिव्ययतीनाम् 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 वस्वेकाजाद्भसाम् वस्वेकाजाद्घसाम् वस्वेकाजाद्घसाम् विभाषागमहनविदविषाम् विभाषागमहन्विदविषाम् विभाषागमहन्विदविषाम् सनिं सनिवांसम् सनिं सनिवांसम् सनिं सनिवांसम् ऋद्धनोऽस्ये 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 अञ्जेस्तिचि अञ्जेस्सिचि अञ्जेस्सिचि तुसुधूञ्भ्यः परस्मैपदेषु स्तुसुधूञ्भ्यः परस्मैपदेषु स्तुसुधूञ्भ्यः परस्मैपदेषु यमरमनमातां सच्च यमरमणमातां सक्च यमरमणमातां सक्च मिपुङ्ग्रञ्ज्वशां सनि
स्मिपुङ्रञ्ज्वशांसनि स्मिपुङ्रञ्ज्वशांसनि किरश्च पञ्चभ्यः किरश्च पञ्चभ्यः किरश्च पञ्चभ्यः रुदादिभ्यः सार्वधातुके हृदादिभ्यः सार्वधातुके हृदादिभ्यः सार्वधातुके ईशस्ते ईशस्से ईशस्से ईडजनोर्ध्वे च ईडजनोर्ध्वे च ईडजनोर्ध्वे च लिङः सलोपोऽनन्त्यस्य लिङ्गः सलोपोऽनन्त्यस्य लिङ्गः सलोपोऽनन्त्यस्य अतो येयः अतो येयः अतो येयः आतो ङितः अतो ङितः अतो ङितः आनेमुक् नेमुक् नेमुक् ईदासः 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 अष्टन आविभक्तौ अष्टन अविभक्तौ अष्टन अविभक्तौ राजोहलि रायोहलि रायोहलि युष्मदस्मदोरनादेशे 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 द्वितीयायाञ्च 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 प्रथमायाश्च द्विवचने भाषायाम् प्रथमायाश्च द्विवचने भाषायां प्रथमायाश्च द्विवचने भाषायां योचि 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 शेषे लोपः शेषे लोपः शेषे लोपः मपर्यन्तस्य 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 युवावौ द्विवचने युवावौ द्विवचने युवावौ द्विवचने यूयवयौजसि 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 स्वाहौसौ त्वाहौसौ त्वाहौसौ तुभ्यमह्यौ ङञि तुभ्यमह्यौ ङै तुभ्यमह्यौ ङै तव ममौ ङसि तव ममौ ङसि तव ममौ ङसि त्वमावेकवचने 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 प्रत्ययोत्तरपदयोश्च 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 त्रिचतुरोस्त्रियान्ति सृचतसृ त्रिचतुरोस्त्रियां तिसृचतसृ त्रिचतुरोस्त्रियां तिसृचतसृ अचिरऋतः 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 जराया जरसंज्ञतरस्याम् जराया जरसंज्ञतरस्यां जराया जरसंज्ञतरस्यां यदादीनामः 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 किमः कः किमः कः किमः कः कुतिहोः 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 क्वाति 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 तदोस्तस्सावनन्त्ययोः तदोस्सवनन्त्ययोः तदोस्सवनन्त्ययोः अदस औसुलोपश्च अदस औसुलोपश्च अदस औसुलोपश्च इदमोवः इदमोमः इदमोमः दश्च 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 यस्सौ यस्सौ यस्सौ
इदोयि पुंसि इदोयि पुंसि इदोयि पुंसि अनाप्यकः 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 हलिलोपः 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 मृजेर्वृद्धिः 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 अचोयिनिति चोन्निति अचोन्निति अत उपधायाः अत उपधायाः अत उपधायाः तद्धितेष्वचामादेः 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 किति च इति च सिचिप्रभावित्सन्न्यचस्तास्वदातो जराया अष्टादश चिचिप्रभावित्सन्न्यचस्तास्वदातो जराया अष्टादश चिचिप्रभावित्सन्न्यचस्तास्वदातो जराया अष्टादश इति पाणिनीयसूत्रपाठे सप्तमाध्याये प्रथमः पादः द्वितीयः पादः इति पाणिनीयसूत्रपाठे सप्तमाध्याये द्वितीयः पादः इति पाणिनीयसूत्रपाठे सप्तमाध्याये द्वितीयः पादः उत्तमं सम्यक् उक्तं धन्यवादाः Now we will do the practice. Devavrata. Yes, Have you Mahodaya. memorized the entire pada? 60, Mahodaya. 60. Okay. Start from first. Yes, Mahodaya. सिचिवृद्धिः परस्मैपदेषु अतोल्रान्तस्य पदव्रजहलन्तस्याजः Don't see नेति the screen. Yes, I'll be Mahodaya. scrolling the screen, but you don't see the screen. Okay, Mahodaya. नेटि हुम्यन्तक्षणस्वसजागृनिष्वेदिताम् ऊर्णोतेर्विभाषा अतो हलादेर्लघोः नेड्वशीकृति तिथुत्र ततसि सुसरकसेषु च एकाच्च उपदेशेऽनुदात्तात् श्रुतः Tell किति that sutra again. एकाच्च एकाच्च उपदेशेऽनुदात्तात् So there, don't stress ekacha. There is no ekacha. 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 ओके महोदय एकाच उपदेशेऽनुदात्तात् श्रियकः किति सनिग्रहगुहोश्च कृसृभृवृस्तुदृसृश्रुवो लिटे स्वेदितो निष्ठायां यस्य विभाषा आदितश्च विभाषाभावादिकर्मणोः क्षुब्धस्वान्तध्वान्तलग्नं लिष्टविरिब्धफाण्टबाढानि मन्थमनस्तमःसक्ता विस्पष्टस्वरानायासभृशेषु कृषिशसि वै यात्ये दृढस्थूलबलयोः प्रभौ परिवृढः कृच्छ्रकहनयोः महोदय अलमलं धन्यवादः धन्यवादः महोदय धन्यवादः नेक्स्ट रविचंद्र महोदय यस् महोदय एकविंशतितः वा आम् प्रभौ परिवृढः कृच्छ्रगहनयोः कषः गुषिरविशब्दने अर्धे सन्निविभ्यः अभेश्चाविदूर्त्ये नेरध्ययने वृत्तम् वादान्तशान्तपूर्णदस्तस्पष्टच्छन्नज्ञप्ताः ऋष्यमत्वरसङ्घुषा स्वनां हृषेर्लोमसु अपचितश्च हृह्वरेश्छन्दसि अपरिह्वृताश्च सोमेह्वरितः ग्रसितस्कभितस्तभितोत्तभितचप्त विकस्ताविशस्त्रशंस्त्रशास्त्रतरुतृ तरुतृ वरुतृ वरूतृ वरीतृ वरूत्रीरुज्ज्वलितिक्षरितिक्षमिति वमित्यमितीति च
अर्धधातुकस्येङ् स्नुक्रमूरनात्मने पदनिमित्ते ग्रहोलिटि दीर्घः वृतो वा न लिङि सिचि च परस्मैपदेषु इट्स निबा लिङि सचोरात्मनेपदेषु स्क्रीन् अलम् अलम् ओके धन्यवादः सम्यक् उक्तम् दोषाः सन्ति वा दोषाः न ज्ञाताः ओके सम्यगेव ओके नमस्ते धन्यवादाः नमस्ते रामकृष्णशास्त्री महोदय रामकृष्णशास्त्री महोदय ओके नमस्काराः इट्स् निवा लिङ्सचोरात्मने पदेषु लिङ्सिचोरात्मने पदेषु there's some the font is not proper but it is linksicho लिङ्सिचोरात्मने पदेषु मृतश्च संयोगादेः त्वरितसूतिसूयति धूम्योदितो वा रथादिभ्यश्च निरः कुशः इन्निष्ठायां तीषसः लुभरुषरिषः सनीवन्तर्धभ्रस्यदम्भुश्रीस्वीयूर्यूर्णु भरज्ञपि सनाम्. Can I tell one more time this one? सनेवन्तर्धभ्रस्यदम्भुश्रीस्वीयूर्यूर्णु भरज्ञपि सनाम् क्लिशक्त्वानिष्ठयोः पूङ्गश्च वसति क्षुधोरिट् अञ्चेः पूजायां लुभो विमोहने जुरूव्रश्च्योक्त्वि उदितो वा शेषि चिकृतच्छ्रुतच्छ्रुतत्रदनृतः गमेरित् परस्मैपदेषु न वृद्भ्यश्चतुर्भ्यः तासि च क्लृपः अचस्तास्वत्थल्यनिटो नित्यम् अचस्तावत्थल्यनिटो नृत्यम् अचस्तास्वत्थल्यनिटो नित्यम् उपदेशे त्वतः ऋतो भारद्वाजस्य बभूथाततन्थ जगृम्भ ववर्थेति निगमे विभाषा सृजि दृशो अलम् महोदय अलम् धन्यवादः सम्यक् उक्तम् नमस्कारः श्रीविद्या इदत्यर्तिव्ययतीनां वस्वेकाजाद्घसां विभाषागमहनविदविषां सनिं सनिवांसं वृद्धनोऽस्ये अञ्चेऽसिचि स्तुसुधून्भ्यः परस्मैपदेषु यमरमनमातां सक्च स्मिपूङ्रञ्ज्वशां सनि किरश्च पञ्चभ्यः रुदादिभ्यः सार्वधातुके ईशस्ये ईडजनोर्ध्वे च लिङ्गः सलोपोऽनन्त्यस्य अतो येयः आतोऽङितः आनेमुक् ईदासः अष्टन आविभक्तौ रायो हलि अलम् धन्यवादाः सम्यक् उक्तम् well recited. Have you memorized the entire pada? Have you recited, memorized fully, he's asking. Yes. Memorized fully, is it? Yes. Very good. धन्यवादाः. Next. हेमा शङ्कर महोदय. हेमा शङ्कर भगिनी. Mahodaya, from which I have not memorized, I can only read. It's okay. Is it okay? From which one? From 85 you can continue. 85. Okay.
रायो हलि युष्मदस्मदोरनादेशे द्वितीयायाञ्च प्रथमायाश्च द्विवचने भाषायां योचि शेषे लोपः मपर्यन्तस्य युवावौ द्विवचने यूयवयौ जसि त्वाहौ सौ तुभ्यमह्यौ ङयि त्वममौ ङसि तव त्वमावेकवचने ममौ ङसि तव ममौ ङसि त्वमावेकवचने प्रत्ययोत्तरपदयोश्च त्रिचतुरो स्त्रियां त्रिसृचतसृ तिसृ तिसृचतसृ अचिर ऋतः जराया जरसन्यतरस्यां त्यदा धन्यवादाः भगिनी धन्यवादाः धन्यवादाः महोदय कन्दालपद्मावती भगिनी राम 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 कुतः एक त्यदादि 101 त्यदादीनां किमः कः त्यदादीनामः त्यदादीनामः किमः कः हुतिहोः तो त्वाति तदोसः सावनन्त्ययोः अदस औ सुलोपश्च इदमो महा दश्च यहसौ इदो पुंसि अनाप्यकः तदन हलिलोपः मृजे वृद्धिः अचोणिनिति अत उपधायाः तद्दितेष्वचा मादेः किति च सिचि प्रभावित्सन्यचस्तस्वदातो जराय अष्टादश सम्यक् सिचि प्रभावित्सन्यचस्तास्वदातो जराय अष्टादश इति पाणिनीयसूत्रपाठे सप्तमाध्याये द्वितीयः पादः सम्यक् वा? उत्तमं धन्यवादः सम्यक् उक्तं धन्यवादाः मेघराज भगिनी नमस्कार सिचि वृद्धिः परस्मैपदेषु अतो फ्रॉम कुतः आरम्भं करोमि फस्ट् सिचि वृद्धिः परस्मैपदेषु अतोल्रान्तस्य व्रज हलन्त्यस्याचः नेटि ह्यम्यन्तक्षणश्वसजागृणिष्वेदिताम् ऊर्णोतेर्विभाषा अतो हलादेर्लघोः नेड्वशीकृति तीतुत्र तथसि सुसरकसेषु च एका च उपदेशेऽनुदात्तात् शुकः किति सनिग्रहगुहोश्च क्रूस्रुभ्रूभ्रूस्तुद्रुश्रुश्रुवो लिटि श्वीदितो निष्ठायां यस्य विभाषा आदितश्च विभाषा भावादिकर्मणोः आचार्य screen little up. The screen is not visible. Okay. शुब्धस्वान्तध्वान्तलग्नम्लिष्टविरिब्धपाण्डबाढानि मन्थमनस्तमसक्ता विस्पष्टा स्वरानाया सभृशेषु विस्पष्टस्वरानाया संभृशेषु नायासभृशेषु इति नायासभृशेषु क्षुब्धस्वान्तध्वान्तलग्नम्लिष्टविरिब्धपाण्डबाढानि मन्थमनस्तमः
विस्पष्ट स्वरानायास भृशेषु उत्तम। धृषिषसि वैयात्ते दृढस्थूलबलयोः। धन्यवादाः। धन्यवादः। Well chanted. Next, सुब्बलक्ष्मी भगिनी। नमस्कारः आचार्य। नमस्कारः। एकविंशतितः खलु? आम्। प्रभौ परिवृढः कृच्छ्रगहनयोः कषः घुषिरविशब्दने अर्धे सन्निविभ्यः अभेश्चाविदूर्ये नेरध्ययने वृत्तं वादान्तशान्तपूर्णदस्तस्पष्टच्छन्नज्ञप्ताः ऋष्यमत्वरसङ्घुषास्वनां हृषेर्लोमसु अपचितश्च हृह्वरेश्छन्दसि अपरिहृताश्च सोमेह्वरितः ग्रसितस्खबितस्थभितोत्थभित चत्त विकस्ताविशस्त्र शंस्त्र शास्त्र तरित्र तरेत्र वरित्र वरत्र वरोत्रीः उज्ज्वलितिर्क्षरिति क्षमिति वमिति अमिति अमितीति च। एकवारं पुनः वदामि महोदय एतत् सूत्रम्। अस्तु। ग्रसितस्खबितस्थभितोत्थभित विशस्त्र शंस्त्र शास्त्र तरित्र तरोत्र वरित्र वरत्र वरोत्रीरुज्ज्वलिति क्षरिति क्षमिति वमित्यमितीति च। आर्धधातुकस्येड्बलादेः स्नु क्रमोरनात्मनेपदनिमित्ते ग्रहोलिटि दीर्घः वृतो वा न लिङ्गि सिचि च परस्मैपदेषु इट्सनिव लिङ्गि धन्यवादाः। सचो। धन्यवादः महोदय। धन्यवादः। The next sutra is ling sicho. Though the text looks as if it is lingi, it is not ni here. Actually, while we write, it should be like this. Wait. Sorry. So while we write, it should come like this. On top of the matra should be there. But in this font, it doesn't support. There's some error in this font. So next, Janaki Rajaram, you told, right? Not today, Mahoday. Oh, okay. Then you can tell. Okay. 41. Astu. Namaste. लिङ्सिचोरात्मनेपदेषु ऋतश्च संयोगादेः स्वरति सूति सूयति गूङूदितो वा रथादिभ्यश्च निरकुशः इण्निष्टायां तीशसः लुभ ऋषरिषः। महोदय किञ्चित् अस्तु। शनिवन्तर्धभ्रश्च दम्भुश्री स्फुर्यूर्णभरज्ञपि सणां क्लिशक्त्वानिष्ठयोः पोङश्च वसति क्षुधोरिट् अंचेः पूजायाम् अंचेः पूजायां लुभो विमोहने जृवृष्ट्योक्त्वी उदितो वा से सिचिकृतचृतचृदत्रिदनृतः। अग्रे महोदय।
अस्तु गमे गमे तद् वक्तव्यम् क्षमतां क्षमतां घमे घमे रिट् परस्मैपदेषु न वृद्भ्यश्चतुर्भ्यः तासि च क्लृपः अचस्तास्वत्तल्यनिटो नित्यम् उपदेशः धन्यवादः सम्यक् उक्तं नेक्स्ट् चित्रा भगिनी नमस्ते महोदय। नमस्कारः। नमस्कारः। अचस्तास्वत्थल्यनिटो नित्यम् उपदेशे त्वतः ऋतो भारद्वाजस्य बभूता ततन्त जगृम्भववर्तेति निगमे विभाषा सृजिदृशोः इडत्यर्थिव्ययतीनां वस्वेकाजाद्गसां विभाषागमहनविदविषां सनिं ससनिवांसं रुद्धनोऽस्ये अञ्जेसिछि स्तु सुधून्यः परस्मैपदेषु यमरमणमातां सक् च स्मिपूङ्रञ्ज्वशांसनि किरश्च पञ्चभ्यः रुदादिभ्यः सार्वधातुके ईशस्से ईडजनोर्ध्वे च लिङ्गः सलोपोऽनन्त्यस्य अतो ये यः आतो ङितः आनेमुक्। धन्यवादः भगिनी धन्यवादः सम्यक् उक्तं। सोनिया भगिनी आङेमुक् ईदासः अष्टन आविभक्तौ रायो हलि युष्मदस्मदोरनादेशे द्वितीयायाञ्च प्रथमायश्च द्विवचने भाषायां योचि शेषे लोपः मपर्यन्तस्य युवावौ द्विवचने यूय वयौ जसि त्वाहौसौ तुभ्यमह्यौ ङयि तव ममौ ङसि तव मावेकवचने त्वमावेकवचने प्रत्ययोत्तरपदयोश्च त्रिचतुरोस्त्रियांस्तिसृच्चतसृ अचिरधृतः जराय जरसन्यतरस्यां त्यदादीनामः किमः कः कुतिहोः त्वाति तादोसः सावनन्त्ययोः अलम् धन्यवादः। सुब्बराव महोदय टेल फ्रॉम 101 नमस्कारं सर नमस्ते नमस्कारः। जराया जरसंयतरस्यां तदादीनामः किमत्कः कुतिहोः त्वाति तदोस्स सावनन्त्ययोः अदस औ सुलोपश्च यदमो महा स्लाइटली अप सर ओके दश्च यस्सौ इदोयि पुंसि अनाप्यकः अलिलोपः मृजेर्वृद्धिः अचो इणिति अथ उपधायाः तद्दितेष्वचामादेः इति च सिचि प्रभौ इट्सनि अचस्त्वा सदातो जराया अष्टादश इति पाणिनीयसूत्रपाठे सप्तमाध्याये द्वितीयः पादः। नमस्कारः। सम्यक् धन्यवादाः। Anyone else who would like to chant? Can you raise your hand? Anyone else who has memorized the entire pada, second pada? Kindly raise your hand if you have memorized the entire pada, second pada. Okay.
Anyone who has memorized till 100? 80? 80. Okay. Those who have memorized till 60, raise your hand. 60. Okay. Devdata. Muttulakshmi Bhagini. Okay. Anyone else who has memorized till 60? Okay. Those who have memorized till 40, raise your hand. 40. Okay. 20. Those who have memorized till 20, raise your hand. Okay. So, Muttulakshmi Bhagini. Ram. Sir, I'm in the middle of in hot defect, so I can't chant today. That's why I didn't raise the hand. Okay. Okay. Sure. Then no problem. Okay. Anyone who wants to see and read, kindly raise your hand. Those who would like to see the text and read. That is, those who have already chanted need not raise again. That is, those who have chanted today. Those who would like to chant now. Is there anyone who would like to go now? Vijay Singh Mahodaya. जी दृष्ट्वा वदामि दृष्ट्वा चिन्ता जी सिचि वृद्धि परस्मै पदेषु अतोरान्तस्य बद्ब्रज हलन्तस्याचः नेटि हयन्त क्षणश्वस जाग्री हयन्त क्षणश्वस जाग्री निष्वेदिताम् ऊर्णोतेर्विभाषा अतो हलादेर्लघो नेडवशीकृति तितुत्र तथसीषु सर्कसेषु च एकाच उपदेशे अनुदात्तात् शुकः किति सनिग्रहगुहोश्च कृश्रीभ्रीस्त्रुद्रुश्रुवोलिटि स्विदितो निष्ठायां यस्य विभाषा आदितश्च विभाषा भावादिकर्मणोः क्षुब्धस्वान्तध्वान्तलग्नम्लिष्टविरब्धि फाटबाढानि मन्थमनस्तमासक्ता विस्पष्टस्वरानायासभृशेषु धृषि शशि वैयात्ये दृढस्थूलवल्यो प्रभौ धन्यवाद. Anyone else who would like to chant? Lang. आचार्य एक प्रश्न अस्ति हकार हेमन्त that pronunciation is difficult in this pada. There are many more afterwards also. So that is very difficult to pronounce. Can you give some tips? First, we need to listen to the audio, either the class teaching recordings or to the Ashtadhyay recordings which are available in this website, or even if you have the tool. So first, see how they are pronounced. So, for example, here it is myanta, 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 myanta. So then try to chant along with that. If you have the anucharanam, that is very well and good. Then try recording and then play it and compare between the recording, your recording and the audio. So that will give you an idea. If you don't get it, you can ask in the class. So if you don't get the exact pronunciation, you can ask. That I did everything, but that pronunciation of hakara, that pressure is not coming from inside. That her.
Yum. Kmya. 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 Mya. It is proper. Need Yum. no, you are telling it as humyanta. Humya. While telling who, you are giving a pause there. Humyanta, you are telling. It is just humyanta. Humyanta. While telling ma, just the air should hit the chest region just before reciting ma. Myanta. Myan. That is better. Myanta. Myanta. Myan. Okay. Dhanyawad Acharya. So these kinds of intricacies, if you don't get when you listen to the audio, you can ask in the class. Sometimes it is not clearly evident what is the exact pronunciation done. So you can ask in the class relating to that. Yeah. Because what happens is, even after doing all these things, we are not comfortable. That is impersonal. Correct. Yes. Correct. This pada, there are some tricky. Yeah, there are many more tricky. Yes. Correct. And the bigger sutras also, there are few intricacies which we need to be very focused about. Yeah, like T, Tutra, like that also. Tongue twisters are there. Correct. Dhanyawad Acharya. Dhanyawada. Lanka Suryakantam. Mahodaya. From 21. प्रभौ परिवृढः कृच्छ्रगहनयो कषः घुषिर्विशब्दने अर्धे घुषिरभिशब्दने अर्धे संनिविभ्यः अभेश्चाविदूर्ये नेरध्ययने वृत्तं वा दान्तशान्तपूर्णदस्तस्पष्टच्छन्नज्ञप्ताः ऋष्यास्वनां ऋषेर्लोमसु अपचित्तश्च हृपरेश्छन्दसि अपरिहृताश्च सोमे हरितः धन्यवादः सम्यक् उक्तं धन्यवादः भगिनी सम्यक् उक्तं विहान् अस्ति वा इतः परं पठतु सम्पूर्णम् ग्रसितस्कभितस्तभितोत्तभितचत्तविकस्ताविशस्त्र शंस्त्र शास्त्र तरुत्र तरुत्र वरुत्र वरुत्र वरुत्रिरुज्ज्वलिति चरिति क्षमिति वमित्यमितीति च आर्धधातुकस्येड्वलादेः स्नुक्रमोरनात्मने पदनिमित्ते ग्रहोलिटि दीर्घः वृतो वा न लिङि सिचि च परस्मैपदेषु इत्सनिवा लिङ्सचोरात्मने पदेषु लिङ्सिचोरात्मने पदेषु ऋतश्च संयोगादेः स्वरति सूति सूयति धून्योदितो वा प्रधादिभ्यश्च निरः कुशः इन्निष्ठायां तीशसः लुभरुषरिषः सनिवन्तर्धभ्रश्च दम्भुश्रिस्प्रयूर्णुभरत्यपि सना क्लिशः त्वानिष्ठयोः पूमश्च वसति क्षुधोरिट अञ्चः पूजायां लुभो विमोहने त्रिवृष्ट्योह्वि उदितो वा शेषिचिकृतनृतः गमेरिट् परस्मैपदेषु न वृद्भ्यश्चतुर्भ्यः दासि च क्लिपः अचस्तास्वत्थल्यनिटो नित्यम् उपदेशे त्वतः ऋतो भारद्वाजस्य
बभूथा ततन्थ जगृम्भवर्ध्येति निगमे विभाषा सृजिदृशोः इडत्यर्थिव्ययतीनां वस्वेकाजाद्धसां विभाषाकमहनविदविषां सनिं ससनिवांसं वृद्धनोऽस्ये अञ्जेस्सिचि स्तुसुधूञ्भ्यः परस्मैपदेषु यमरमनमातां सप्त स्मिपुङ्रञ्ज्वशांसनि किरस्तपञ्चभ्यः रुदादिभ्यः सार्वधातुके ईशस्य ईडजनोऽर्ध्वे च लिङ्गस्सलोपोऽनन्त्यस्य अतो येयः आतो मितः आनेमुक ईदासः अष्टन आविभक्तौ रायो हलि युष्मदस्मदोरनादेशे द्वितीयायाञ्च प्रथमायास्तद्विवचने भाषायां योचि शेषे लोपः मपर्यन्तस्य युवावौ द्विवचने यूयवयौजसि त्वाहौसौ तुभ्यमह्यौ ङै तवममौ ङसि त्वमावेकवचने प्रत्ययोत्तरपदयोश्च त्रिचतुरो स्त्रियां तिसृचतसृ अचिरऋतः जराया जरसंज्ञतरस्यां यदादीनामः किमः कः कुतिहोः क्वाति तदोस्सस्सावनन्त्ययोः अदस औसु लोपश्च इदमोमः दश्च यस्सौ इदोय् पुंसि अनाप्यकः हलिलोपः नृजेर्वृद्धिः अचोङ्निति अत उपधायाः तद्धितेष्वचामादेः किति च सिचिप्रभाविट्संज्ञतस्तास्वदातो जराया अष्टादश इति पाणिनीयसूत्रपाठे सप्तमाध्याये द्वितीयः पाठः सम्यक्. So we will end today's class with this. Mahodaya, Rajah. there is a doubt, Mahodaya. Pritchard. Mahodaya, 64th Sutra in this ashtadhyaya.com audio, they said Babhuta Tatantra Jagrubhma. Jagrub. Is it? No, I think it is Jagrambha. Sorry, Jagrabhama. Okay, There is Mahodaya. a mistake. Sorry. Well spotted. Wait, what's it? Jagrabhama. I'll check in my book also only. I think it is Jagrabhama. Okay, Mahodaya. Dhanyavadah. Dhanyavada, Mahodaya. We'll end this class with this. येनाक्षरसमाम्नाजमधिगम्य महेश्वरात् नमो व्याकरणं प्रोक्तं तस्मै पाण्यजे नमः लोकाः समस्ताः सुखिनो भवन्तु सर्वेभ्यः धन्यवादाः अग्रिमकक्षायां पुनः मेलिष्यामः